हरि ओम। दशकं 59। तद्वपूर्णवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमात् तद्विलोकनरतास्ततस्ततः गोपिकास्तवनसे हिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः तद्विलासकथया विरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपटले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां मारबाणदुतखेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं सदृशदामपि प्रभो तावकं व्यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्तमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावान् मोक्षोपायो यत्न तस्या न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायण अखिल गुरु भगवन् नमस्ते। हरि ओम।